शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्दरुरुद्रमरुतः स्तुन्वानी दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्दरुरुद्रमरुतः स्तुन्वानी दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्दरुरुद्रमरुतः स्तुन्वानी दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्दरुरुद्रमरुतः स्तुन्वानी दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं
वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे
साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्द्ररुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्द्ररुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्द्ररुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णो भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुणैन्द्ररुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः।
शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमनविदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमनविदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमनविदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रुरुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमनविदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं
वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रो रुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रो रुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रो रुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तकमलनयनं योगिविद्यार्णगमयं वन्दे विष्णु भवभयहरं सर्वलौकिकनाथं यं ब्रह्मवरुण इन्द्रो रुद्रमरुतः स्तुन्वानि दिवये सत्त्ववेदे साङ्गपदकर्मोपनिषदै गारयन्ति यं सामगः ध्यानावस्थित तदतेन मनसा पश्यति यं योगिनो यस्य यातमन विदुः सुरासुरगणा देव्याय तस्मै नमः।